ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्ण परमात्मने नमः। श्रीमत् नारायणीयं दशकम् 22 अजामिलोपाख्यानम्। अजामिलो नाम महीसुरपुरा चरन् विभो धर्म पदान् गृहाश्रमे गुरोर्गिरा काननमेत्य दृष्टवान् सुदुष्टशीलां कुलडां मदाकुलां स्वधप्रशान्तोऽपि तदा कृदाशया स्वधर्मनृसृज्यतया समारमन् अधर्मकारी दशमी भवन् पुनर्दधौ भवन्नामयुधे सुधीरिधिम् न स मृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीण विलक्षयन्विया पुरामनाक् त्वल्स्मृतिवासनाबलात् जुहावनारायणनामगं सुदम् दुराशयस्यापि तदास्य निर्गतत्वदीयनामाक्षरमात्र वैभवात् पुरो विवेदुर् भवदीयपाशदा चतुर्भुजापीदपडामनोरमा अमुं च सम्भाष्य विकर्षदो वडान् विमुञ्चिदित्यारुरुदुर्बलादमे निवारिदास्ते च भवच्छनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृते विभो दण्डनमस्ति पण्डिताः न निष्कृते किं विदिदा भवादृशात् इति प्रभो त्वत्पुरुषाभाषिरे सुधिस्मृतिभ्यां विहिदा व्रतादया पुनन्दि पापं न लुनन्दि वासनाम् अनन्दसेवा तु निगन्धनीदुयीर् इति प्रभो त्वल्पुरुषाभाषिरे अनेन भो जन्मसहस्रकोटिभिः कृतेषु पवेष्भिः निष्कृति कृदाय दग्रहे नाम भयाकुलो हरेर्इति प्रभो त्वत्पुरुषा बभाषिरे नृणामबुद्ध्याभि मुकुन्दकीर्तनं दहत्यौगान् महमहिमास्य तादृशा यदाग्निरेधांसि यदौषधं गदाल् इति प्रभो त्वत्पुरुषा बभाषिरे इतीरितेर्न्याम्य बडैरभास्यते भवद्बडानां च गणे विरोहिते भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्बडैरसौ स्वकिङ्गिरावेदनाशङ्कितो यमत्तदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यशिशिक्षदुच्चकैः सदेव वादालयनादपाहि मां सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द सर्वं श्रीकृष्णपादारविन्दार्पणमस्तु।